वंदे संस्कृतमातरम्। अयि मान्याः संस्कृतप्रणयिनः, श्रावणपूर्णिमा दिनं बहोः कालात् संस्कृतदिनम् इति आचरन्तः स्मः। केषुचन प्रदेशेषु संस्कृतसप्ताहः इति एषः कार्यक्रमः आचर्यते। केषुचन प्रदेशेषु छात्राणां प्रतिभाविकासाय भिन्नभिन्नस्पर्धाः संस्कृतविषये आयोजयन्ति। एषः कार्यक्रमः न केवलं भारतीयानां परन्तु समग्रप्रपञ्चे अपि संस्कृतदिनम् इति वयम् आचरन्तः स्मः संस्कृतभारती परतया। इदानीं मैसूरु संस्कृतभारती घटकेन एषः कार्यक्रमः आयोजितः वर्तते। तस्मिन् विषये मम कृते अस्माकं कृते मम कृते इति न अस्माकं कृते प्रतिदिनं प्रतिक्षणम् आजीवनं भिन्न भिन्न गुरवः मार्गदर्शनं कुर्वन्तः भवन्ति। ते गुरवः चरः भवेयुः, अचराः अपि भवेयुः। तद्विषये वेदव्यास प्रणीत श्रीमद्भागवते 11 स्कन्धे कथा अवधूत गीता इति एका घटना अस्ति। अवधूत गीता नाम अवधूतः वयं सर्वे जानीमः, जीवने व्यक्तिगत जीवने कस्यापि सम्बन्धः नास्ति, तादृशः सः स्थितप्रज्ञः इति अपि अवधूतशब्दं वक्तुं शक्यते। अत्र अवधूतः युवकः वर्तते। श्रीकृष्णस्य मूलपुरुषः यदुमहाराजः एकवारं तादृशं युवानम् अवधूतं दृष्ट्वा, महोदय, भवान् एवं कस्यापि प्रलोभनस्य वशः अभूत्वा कथं जीवने विचरिष्यति इति प्रश्नं करोति। अनन्तरं भवती कामक्रोधादि गुणाः अपि न उत्पद्यन्ते वा इत्यपि प्रश्नं पृच्छति। जनेषु दह्यमानेषु कामलोभदवाग्निना न तप्यसेऽग्निना मुक्तो गंगां भस्त इव द्वीपः। गंगा नदी मध्ये यथा द्वीपः वर्तते, तटस्थं भवति, तादृशः भवान् तटस्थः वर्तते। तत् कथम् इति अहम् आश्चर्यम् अनुभवामि। अत्र भवतः कृते ताटस्थ्यम् अथवा स्थितप्रज्ञतां पाठितवान् गुरुः कः इति प्रश्नं करोति। तदा अवधूतः वदति, भवतः प्रश्नः योग्यः अस्ति। गुरुः एकाक्षरं यः पाठयति सः गुरुः इति वयं लौकिक रूढिमध्ये पश्यामः। परन्तु मम कृते 24 गुरवः सन्ति। ते सर्वे गुरवः अपि प्रपञ्चसम्बद्धाः एव। अतः मम गुरुः नाम प्रपञ्चः एव महागुरुः इति अवधूतः वदति। प्रपञ्चस्य गुरुः एवं वयम् अन्यदृष्ट्या पश्यामः चेत् वसुदेव सुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। कृष्ण भगवान् समग्र प्रपञ्चस्य गुरु। परन्तु एतत् लौकिकरीत्या, परन्तु अवधूतस्य गुरुः, अवधूतः श्रीकृष्णस्य बहु पुरातनः। अतः सः मम गुरुः 24 इति वदति। वयम् इदानीं तेषां 24 गुरूणां किञ्चित् अवलोकनं
कुर्मः। प्रथमः गुरुः भूमि। वयं प्रतिदिनं प्रातःकाले उत्थाय समुद्रवसने देवी पर्वतस्तनमण्डले विष्णुपत्नी नमस्तुभ्यं पादस्पर्शं क्षमस्व मे। भूमिदेवी महाभागे विष्णुप्रियतमे शुभे त्वां नत्वा विचरिष्यामि सर्वयात्रा प्रवर्तने इति प्रार्थनां कुर्मः। वयं प्रार्थनां कुर्मः, अनन्तरं शय्यातः अधः भूमातुः उपरि अस्माकं पादं स्थापयामः। तयोः पादयोः एव वयं गृहं, ग्रामं, नगरम्, अस्माकम् उद्योगक्षेत्रं सर्वत्र अटामः। अनन्तरं भूमौ नानाविध कर्माणि अपि कुर्मः। क्षुवनम् अपि कृत्वा वयं यत्र कुत्रापि स्ठीवनम् अपि कुर्मः। पुनः प्रातःकाले अनन्तरदिने प्रातःकाले क्षम्यतां देवी इति प्रार्थयामः। भूदेवी सहनायाः प्रतिमूर्तिः, क्षमायाः प्रतिमूर्तिः। अहं भूमितः सहनां पठितवान्। यथा अस्माकं माता पुत्राणां पुत्रीणां बाल्यावस्थायां यत् किमपि कृतं चेदपि यथा सहते, तथा भूमाता अपि अस्माकं सर्वेषां दोषान् सहते। अतः अहं सहनागुणं भूमातुः पठितवान् इति वदति। तत्र रामायणे एकं दृश्यम् आगच्छति। रावणस्य समग्रं लङ्कां दहनं कृत्वा आञ्जनेयः अशोकवनम् एकं न दग्धवान्। तदा सीतायाः समीपे आगत्य, अम्ब, भवतः मेलनं जातं, रामाय सन्देशं नयामि। भवत्याः कृते अत्र याः राक्षस्यः पीडां दत्तवत्यः ताः अहं मारयामि, अत्रैव सन्ति, ताः अहं मारयामि इति आञ्जनेयः विज्ञप्तिं करोति। तदा सीतामाता वदति, नैव, ताः केवलं भूपालस्य रावणस्य आज्ञां पालितवत्यः, तासां हननं मास्तु इति सीता सहनां प्रदर्शयति। किमर्थं? सीता साक्षात् भूमिसुता इति वयं सीतायाः सहनां, भूमेः सहनामपि वयं ज्ञातुं शक्नुमः। द्वितीयः गुरुः वायुः। वायुः, प्राणवायुः अपि अस्माकं मुख्यम् अस्ति, तथा बाह्यवायुः अपि अस्ति। बाह्यवायुः नास्ति चेत् वयं न जीवामः, प्राणवायुः नास्ति चेदपि वयं न जीवामः। द्वयोः अपि परस्परमेलनं, बाह्यवायुः, प्राणवायुः। तन्मध्ये पुनः अस्माकं शरीरे पञ्च प्राणवायवः सन्ति इत्यपि वयं जानीमः। वायुः परिमलमपि स्वीकरोति, दुर्गन्धमपि स्वीकरोति, तत्सर्वं सर्वत्र प्रसारयति। ओ, एषः सुगन्धः, एषः दुर्गन्धः इति भेदभावनां वायुः न करोति। अतः भेदभावना विषयं न करणीयम् इति अहं वायुतः पठितवान् इति वदति। एवं कथनसन्दर्भे महाभारतस्य एका घटना स्मरणं भवति। तत्र महाभारते युद्धं समाप्तं। युद्धस्य समाप्ति अनन्तरं भीष्माचार्यस्य शरमञ्चे भीष्माचार्यः
युद्धभूमौ शयितवान् अस्ति। तस्य समीपे पाण्डवाः आगच्छन्ति, कृष्णः अपि आगच्छति। तदा कृष्णः धर्मराजः भीष्माचार्यं प्रार्थयति, महोदय धर्मरहस्यं सूचयतु इति। भीष्माचार्यः तत्र महाभारते भीष्मपर्व इत्येव वर्तते। भीष्मपर्वे यथेष्टं विवरणं करोति। तदा पार्श्वे पाण्डवानां पार्श्वे स्थिता द्रौपदी अपहसति। एषः उपन्यासं करोति, धर्मरहस्यम् अस्मान् प्रति वदन् अस्ति, परन्तु एतस्य धर्मरहस्य कथनबुद्धिः तदा कुत्र गता आसीत् इति व्यङ्ग्यभावेन हसति। तदा भीष्माचार्यः तां दृष्ट्वा किमर्थं हसति इति द्रौपदीं पृच्छति। तदा द्रौपदी, पितामहः भवतः कथनं धर्मरहस्यम् इदानीं यत् सूचितं तत् सर्वं सत्यं, परन्तु यदा दुःशासनः मम शाटिकां प्रगृह्य मानापहरणं कृतवान् तदा भवतः धर्मबुद्धिः कुत्र गता आसीत् इति मम स्मरणम् अभवत्, अतः हसितवती। तदा भीष्माचार्यः वदति, अन्नप्रभावः इति, नाम आहारशुद्धौ सत्त्वशुद्धिः इति जानीमः। अहं दुर्योधनादीनाम् आहारे तेषां ऋणे बद्धः आसम्, अतः मया किमपि कर्तुम् अशक्यम् अभवत्। इदानीं शराघातेन सः रक्तः दुर्योधनादीनं रक्तादिकं बहिः स्रवणम् अभवत्, तेषाम् अन्नऋणं बहिर्गतम्। अतः इदानीम् अहं बाल्ये गुरुकुले परशुरामसन्निधौ, आश्चर्यं भवति, भीष्माचार्यः परशुरामसन्निधौ द्वापरयुगे 65 वर्षाणि अध्ययनं कृतवान्। 65 वर्षाणि तत्सर्वं गुरुकुलविद्याभ्यासस्य स्मरणम् इदानीं रक्तस्रवणेन स्मरणम् अभवत्। अतः इदानीं धर्मरहस्यं पदम् अहं वदन् अस्मि इति वदति। एकत्र वायुः प्रभावः, एकत्र आहारस्यापि प्रभावः अस्माकं मनः नियन्त्रयितुं समतोलनं कर्तुं प्रभावः भवति। तथा आकाशः, तृतीयः अंशः आकाशः। आकाशः विशालः, अस्माकं मनः अपि दुःखं वा भवतु सुखं वा भवतु कष्टं वा भवतु ऐहिकसम्पत् वा आगच्छतु विशालं भवेत्। केचन लोके वयं पश्यामः, केचन धने आगते उन्मत्ताः भवन्ति, केचन धनं नास्ति इति रोदनं कुर्वन्तः भवन्ति। एवं न भवेत्। यतोहि आकाशस्य उदाहरणम्, आकाशः यथेष्टं वर्षाकाले पश्यामः चेत् मेघाः आकाशं परितः आगच्छन्ति। ओ मेघाः आगताः, अहम् इदानीं वर्षां करोमि इति आकाशः गर्वं न वहति। ग्रीष्मकाले मेघाः न दृश्यन्ते, ओ इदानीं मेघाः न सन्ति, मम खेदः भवति इत्यपि खेदमपि न प्राप्नोति। यदा मेघः तत्र प्रसारणं भवति, तत् एकत्रैव स्थित्वा वर्षां
न करोति। समग्र भूमण्डलमपि तत्तत् कालीन सन्दर्भं दृष्ट्वा आकाशः प्रसारयति वर्षां। तथा अस्माकं गुणः अपि आकाशवत् विशालः भवेत्। एषः मदीयः, एषः त्वदीयः, एषः भवदीयः इति भावना न भवेत्। उदारचरितानां तु वसुधैव कुटुम्बकम् इति तत्त्वम् अहम् आकाशतः पठितवान् इति वदति। अनन्तरं जलं, जलमपि एकः गुरुः आसीत् इति वदति। जलं वयं नदी मध्ये, तटाके, कासारेषु पश्यामः। तत्र अस्माभिः यदा शिलाक्षेपणं कुर्मः तदा जलं तरङ्गितं भवति। वयं शिलाक्षेपणं विना 5 निमेषं तत्रैव स्थित्वा नदीजलं, कासारजलम् एकदृष्ट्या एव पश्यामः चेत् निर्मलं, पवित्रं, स्वच्छं, पूतं च भवति। आरोग्यविज्ञाने वदन्ति सङ्गृहीतजलस्य अपेक्षया नदीजलस्य पानं वरं। यतोहि नदी स्वीय परिधौ यत् कश्मलम् आगच्छति तत् नयन्ती एव भवति। तद्वारा जलं स्वच्छमपि भवति। अतः प्रवहत् जलम् आरोग्याय हितकरम् इति आरोग्यविदः वदन्ति। स्वच्छता गुणं, निर्मल गुणं अहं जलतः पठितवान् इति वदति। स्वच्छ प्रकृतितस्निग्धो मधुरस्तीर्थवन्त्रिणां मुनिपुनात्यगां मित्रमीक्षा स्पर्शकीर्तनैः इति तत्र भागवते प्रोक्तम्। अनन्तरं रामायणस्य उगमविषये पश्यामः चेत् तत्र भरद्वाज इति शिष्येण सह वाल्मीकिः तमसा नदीं प्रति स्नानार्थं गच्छन् अस्ति। तमसा नदीं गच्छति। तत्र तमसा नदीं वर्णयति वाल्मीकिः। अकर्दममिदं तीर्थं भरद्वाज निशामय रमणीयं प्रसन्नाम्बु सन्मनुष्य मनो यथा। सज्जनानां मनः यथा कलुषितं न भवति। इतोपि स्नानं न कृतवान्, जले पादं न स्थापितवान्। यदि पादं स्थापयति कर्दमं भवति। पादस्थापनात् पूर्वं तटे एव स्थित्वा पश्यति चेत् सा तमसा नदी अकर्दमा। कर्दमः इत्युक्ते कश्मलरहिता अस्ति। तत् कश्मलरहितत्वं कथम् अस्ति इत्युक्ते सज्जनानां मनः यथा निर्मलं पवित्रं भवति तथा एषा नदी तमसा अस्ति इति वर्णयति। जलेन अहं पवित्रगुणं, निर्मलगुणं पठितवान्। पञ्चमः अग्निः। अग्निः वयं यत् स्थापयामः तत् सर्वं दहति। अग्नौ, अग्नेः स्वभावः अग्निः सर्वभक्षकः इति। अग्निः सर्वभक्षकः, सर्वं स्वीकरोति। तथा एव अस्माभिः। परन्तु अग्निः एकैकदा न दृश्यते। स्फुलिङ्गः न दृश्यते। उपरि भस्माच्छादितं भवति। यदा वयं भस्मा उपरि फूत् कुर्मः तदा अन्तस्थस्फुलिङ्गः बहिः दृश्यते। तस्य उपरि काष्ठं वा पत्रं वा पर्णं वा किमपि स्थापयित्वा वयं फूत् कुर्मः चेत्, व्यजनेन बीजयामः चेत् स्फुलिङ्गः अग्निरूपेण परिवर्तितः भवति।
तथा यः श्रेयः इच्छति, श्रेयः प्रेयः इति द्वौ स्तः। श्रेयः अस्मिन् लोके अस्माकं कृते या कीर्तिः इत्यादिकं लभ्यते सः श्रेयः इति कथ्यते। अस्माकं परलोकगमनानन्तरं मरणानन्तरं तत्र देवलोके वा नरकलोके वा वयं गच्छामः इति अस्माकं भावना। तत्र गन्तुं या क्रिया अत्र अस्मिन् भूलोके क्रियते तद्वारा यत्र वयं गच्छामः सः प्रेयसा लभ्यते। लौकिकसम्बद्धः श्रेयः, पारलौकिकसम्बद्धः प्रेयः इति। अग्निः उपासना करणीया। प्रतिदिनं ब्रह्मचारिणः वैश्वानर अग्निकार्यं कुर्वन्ति, गृहस्थाः वैश्वदेवं कुर्वन्ति। नाम अग्नये आहारं समर्प्य एव स्वीकुर्वन्ति। तथा भगवान् अपि अग्निस्वरूपः, अरण्ययोनिर्नीतो जातवेदः, गुरुशिष्यौ अग्निरिव भवतः। यथा आरणी इति काष्ठं भवति, आरणिमन्थनद्वारा अग्नि प्रज्वालनं, सत्रेषु यागेषु अग्निं तथा उत्पादयन्ति। गुरुशिष्यौ तथा अग्नि अरणिकाष्ठ इव भवति चेत् तत्र चिन्तन मंथनं भवति। तदा गुरुः शिष्याय सत्ज्ञानं भगवज्ञानं च बोधयति। अग्निरिव मार्गदर्शनं करोति गुरुः। शिष्यः अरणिः, गुरुः अग्निः। अतः गुरुद्वारा अग्निद्वारा वयम् अमूल्यं सन्देशं प्राप्तुं शक्नुमः। चन्द्रः, चन्द्रस्य कृते शुक्लपक्षः कृष्णपक्षः। शुक्लपक्षे वृद्धिं गच्छति, कृष्णपक्षे क्षयं याति इति शृणुमः। परन्तु चन्द्रमण्डलस्य कृते तद्वयमपि नास्ति। अस्माकं शरीरायापि उत्पत्तिः अपि अस्ति, नाशोऽपि अस्ति शरीराय। परन्तु आत्मने अस्माकम् अन्तः आत्मा इति अस्ति। आत्मा अस्माकं मरणानन्तरम् अन्यदेहं प्रविशति। अतः आत्मनः कृते वृद्धिक्षयः नास्ति। अतः अहं वृद्धिक्षय नाम आधिक्यं न्यूनं नास्ति अस्ति, क्षीणः अभवं वर्धितः अभवम् इति भावनां चन्द्रद्वारा पठितवान् इति अवधूतः वदति। सूर्यः, सूर्यः यत्र यत्र जलं दृश्यते, तटाकः भवतु, वापी भवतु, कूपः भवतु, समुद्रः भवतु, सर्वत्र जलं स्वीकरोति सूर्यः। नाम सूर्यः स्वकिरणैः चूषणं करोति। परन्तु तत् किमपि जलं भवति, दुर्गन्धितं भवति, अकल्मषं जलं भवति, कल्मषं जलं भवति सर्वं। परन्तु समुद्रस्य जलं तु लवणयुतं भवति। तादृशं सर्वं जलं स्वीकरोति ग्रीष्मकाले। यदा वर्षाकालः आरम्भः भवति तदा
तत् जलं तेन संगृहीतं जलं मेघे प्रेषयित्वा मेघद्वारा स्वच्छीकृत्य फिल्टर् कृत्वा उत्तमं जलं वर्षारूपेण प्रेषयति। आरोग्याय अपि साक्षात् वर्षाजलम् उत्तमम्। परन्तु छदि उपरि आगतं जलं, वृक्षतः उपरि आगतं जलं, तादृशं किञ्चित् अस्माभिः अधिक प्रयत्नं कृत्वा स्वच्छीकरणीयं। परन्तु साक्षात् वृष्टितः मध्ये एव वयं पात्रं गृहीत्वा यदि उपयोगं कुर्मः, आरोग्याय वर्षाजलम् उत्तमम्। अतः एव इदानीं सर्वत्र वर्षाजलसंग्रहणं, रेन वाटर कंसर्वेशन इत्यादि कार्यक्रमं कुर्वन्तः स्मः। अन्यान्य नगरेषु नूतनं गृहं निर्माणं करणीयं चेत् प्रथमं पालिका द्वारा, महानगरपालिका द्वारा अनुमतिः प्राप्तव्या। अनुमतिः दीयते। कथम् इत्युक्ते वर्षाजलस्य संग्रहः अनिवार्यतया करणीयः, तदा नूतनगृहस्य निर्माणार्थम् अनुमतिः दातव्या। एकरीत्या परिसरस्य जलस्य च रक्षणार्थम् एषः उपायः। सूर्यः सूर्यद्वारा निर्लिप्ततां वयं पठितुं शक्नुमः। निर्लिप्तता, तदा एव उक्तवान्, एषः मदीयः एषः त्वदीयः इति भावनां विहाय निर्लिप्ततां। वर्षा एतत् तटाकजलं वा, एतत् कूपजलं वा, एतत् समुद्रजलं वा, एवं सः परीक्षां किमपि न करोति सूर्यः। तथा वयमपि उत्तमविचारस्वीकरणसन्दर्भे निर्लिप्ततया, तत्र आक्षेपं विना निर्लिप्ततया स्वीकरणीयम् उत्तमविचारः। आनो भद्रा क्रतवो यन्तु विश्वतः इति वेदमन्त्रम्। यतः उत्तमविचाराः आगच्छन्ति, तत् स्वदेशतः वा भवतु विदेशतः वा भवतु, शुकतः वा भवतु शिशोर्वा भवतु, उत्तमविचाराः आगच्छन्ति चेत् ते स्वीकरणीयाः इति प्रमुखम् उदाहरणं सूर्यः। सूर्यतः अहम् एतद् विषयम् अवगतवान्। कपोतः, पारावतः इत्यपि अपरं नाम। एका कपोत दम्पती जीवनं कुरुतः। वृक्षस्य नीडे तेषां, वृक्षस्य उपरि तेषां नीडः अस्ति। एकदा एकव्याधः, पति कपोतः आहारार्थं बहिः गतवान्। नीडे पत्नी कपोती, तस्याः शिशवः च सन्ति। एकः व्याधः आगत्य पत्नी पुत्रान् स्वीकृत्य मारयति, नयति। कपोतः आहारसंग्रहणं कृत्वा नीडं पश्यति, तत्र कपोती नास्ति, शिशवः अपि न सन्ति। तत्र वातावरणं सर्वं दृष्ट्वा प्रायशः व्याधस्य कुकार्यम् इति चिन्तयित्वा कपोतः अपि जीवार्पणं करोति। नाम बन्धुत्वमोहः। मम पुत्रः, मम पतिः, मम पत्नी इति अधिक व्यामोहः न करणीयः। यतोहि जातस्य हि ध्रुवं मृत्युः। चराचर प्रपंचे यत् निर्मितं वस्तु भवति, यत् भगवता सृष्टं
वस्तु भवति तत् सर्वस्यापि नाशः अस्ति एव। एकस्य वस्तुनः 10 वर्षम्, एकस्य व्यक्तेः 100 वर्षम्। अतः तन्मध्ये अधिकः व्यामोहः न कार्यः इति एतस्य कपोत प्राणार्पणं यत् कृतवान् तद्वारा अहं व्यामोहः न मोहः आवश्यकः। मोहः इत्युक्ते वयं संसारे स्मः इति कारणेन मम पत्नी पुत्रः तेषां पालनं रक्षणं शिक्षणम् उद्योगं जीवनं लोकरूढिः। परन्तु तत्रैव अकस्मात् किमपि घटितं चेत् तद्विषये खेदम् अनुभूय अस्माकं जीवाय हानिः न करणीया, नाम व्यामोहः न कार्यः इति कपोत दंपती द्वारा पठितवान्। अजगरः अजगरः अर्थं वयं जानीमः एव। अजगरः स्व आहारार्थं प्रयत्नं न करोति। केवलं तस्य गात्रं तु बृहत् गात्रं। कुंभकर्ण इव सर्वदा निद्रां करोति। यदि वयं अजगरः आहारार्थं प्रयत्नं न करोति, कुंभकर्ण इव सर्वदा शयनं करोति, परन्तु तस्य समीपे यः जीवी प्राणी वा भवतु पशुः वा भवतु मनुष्यो वा भवतु आगच्छति चेत् खादति, गृहीत्वा खादति, अनुक्षणं खादति। तत् तस्य उदरे रक्षयित्वा कालान्तरे जीर्णं करोति। पुनः मासत्रयं स्वस्थः स्व आहारार्थम् अथवा उद्योगार्थं परिश्रमार्थं किमपि न करोति। तथा वयमपि अधिकं वृत्तिः करणीया, जीवनं करणीयम् इति अधिकम् उद्योगस्य अन्वेषणे प्रयत्नः न कार्यः। लब्धः चेत् उत्तमः, नो चेत् चिन्ता मास्तु इति तटस्थभावेन वर्तनीयम्। अद्य धनं लब्धं, एकमासनिमित्तं समस्या नास्ति इति तटस्थेन भाव्यम्। अद्य संग्रहणं पुनः श्वः अपि संग्रहणम् एवं चेत् कष्टं भवति। यतोहि अन्यस्य उद्योगः अन्यस्य कार्यस्य कृते अस्माभिः आघातः कृतः इव भवति। अतः एकमेव कार्यं कुर्यात्। तदपि अहमेव करोमि, एतदपि अहमेव करोमि इत्युक्ते अन्यद्वयोः कार्यहानिः, तयोः जीवनहानिः अपि भवति। अतः अजगर इव उद्योगविषये आहारविषये अधिकः प्रयत्नः करणीयः। यतोहि भगवान् कथञ्चित् प्रतिजीविने अपि आहारं तस्मिन् समये व्यवस्थां करोति एव, परन्तु आहार स्वीकरणे अस्माभिः प्रयत्नः कार्यः। समुद्रः अपि वर्षाकाले अधिकं जलम् आगतम् इति उल्लसितः न भवति। ग्रीष्मकाले वर्षा न आगता, इदानीं सर्वं जलं सूर्यः स्वीकुर्वन् अस्ति इति खेदमपि न प्राप्नोति। समानभावेन भवति। अतः वर्षाकालेन समुद्रेण अहं समानतां पठितवान्। पतङ्गः दीपं पश्यति, तैलदीपम् इति चिन्तयामः अथवा विद्युद्दीपः इत्यपि चिन्तयामः। तस्य समीपे एषः मम आहारः इति गच्छति, परन्तु शाखेन दग्धः भवति।
तथा एव वयं यत्किमपि वस्तु दृष्ट्वा एतत् प्राप्तव्यमेव इति वयं छलं स्वीकृत्य तत् यथा कथञ्चित् वा भवतु एकस्य वा द्वयोः वा मारणं वा कृत्वा तत् प्राप्नोमि इति वयं यदि प्रयत्नं कुर्मः पतङ्ग इव दग्धाः भवामः। अतः अधिक व्यामोहः न करणीयः इत्यपि अहं पतङ्गेन पठितवान्। मधुमक्षिका भिन्न भिन्न पुष्पेभ्यः मकरन्दं स्वीकृत्य संग्रहं करोति। एकं दिनं न एकैकवर्षमपि संग्रहं करोति अन्यान्य प्रदेशेषु। परन्तु वने चेत् तत् मधु दृष्ट्वा भल्लूकाः स्वीकुर्वन्ति। नगरे गृहे चेत् मधु अहमेव पिबामि इति तत् संग्रह बुद्धिं करोति मधुमक्षिका, परन्तु तत् अन्यस्य हस्तं गच्छति। अतः अधिक संग्रहं कृत्वा यावदस्ति तावत् उपयोगः करणीयः। अद्य मास्तु श्वः कृते परश्वः आगामि मासे आगामि वर्षे इति संग्रहः न करणीयः। धनस्य वा भवतु वस्तुनः वा भवतु संग्रहेण सह निरन्तरं विनिमयः उपयोगः आवश्यकः। तदा एव तस्य वस्तुनः मौल्यं ज्ञायते। अतः मधुमक्षिका द्वारा संग्रह न करणीयः इति अहं पठितवान्। गजः स्त्री गजस्य संपर्कार्थं प्रयत्नं करोति। सलगः स्त्री संपर्कार्थं प्रयत्नं करोति, परन्तु गजं ये ग्रहीतुम् आगच्छन्ति व्याधाः तत्र वनेषु खेड्डा इति कुर्वन्ति। अत्र पुरुषगजः अस्ति, इदानीम् अत्र आगच्छति इति तेषाम् एका कल्पना भवति व्याधानाम्। अतः खेड्डा इति गर्तं महत् गर्तं स्थापयन्ति। एषा स्त्री संपर्कस्य एकः तत्र सुगन्धः आगच्छति। तादृशं सुगन्धं आघ्राय तत्र गच्छति, गर्ते पतति। अतः स्त्री विषये यदि वयं चिन्तयामः वयमपि महत् गर्ते पतामः। अतः गजद्वारा स्त्री व्यामोहः न कार्यः इति पठितवान्। व्याधः अपि तथैव प्राणिनां चर्म स्वीकृत्य संग्रहं करोति। अनन्तरं वनौषधि अपि भिन्न वनौषधीः अपि स्वीकृत्य संग्रहं करोति। अनन्तरं शावकादीन् अहं नगरेषु विक्रयणं करोमि इत्यपि संग्रहणं करोति। गजदन्तान् व्याघ्रनखान् च संग्रहं करोति। नाम संग्रहबुद्धिः, परन्तु तत्सर्वं कालान्तरे तस्य व्याधस्य नगरगमनात् पूर्वमेव अन्यस्य हस्तं गच्छति। नो चेत् मध्यरात्रौ यदि तस्य व्याधस्य गृहम् उटजं वने एव अस्ति चेत् गज इत्यादि क्रूरप्राणिनां नाशनद्वारा नाशं भवति। अतः व्याधस्य अपि संग्रहगुणः एव, संग्रहः न कार्यः। मृगः हरिणस्य ग्रहणार्थं व्याधः वाद्यं वादयन्ति। तत् वाद्यं बहु श्रवणमधुरम् अस्ति इति हरिणः शृण्वन् तिष्ठति। तदा व्याधस्य सहचराः अन्यद्वारा
अन्यदिक्तः आगत्य जालं प्रसार्य हरिणं गृह्णन्ति। अतः वयं लौकिक संभाषण नाम विशेषतया यतयः सन्यासिनः लौकिकगीताय लौकिकव्यवहाराय कर्णं न स्थापयेयुः। यदि कर्णं स्थापयन्ति तेषां यतित्वं सन्यासित्वं नश्यति। अतः एव यतयः एकस्मिन् ग्रामे एकस्मिन् नगरे दिनत्रयं न वसेयुः। अनन्तरं तेषां समीपं महिलाः न गच्छेयुः इति नियमः वर्तते। अतः अस्माकं श्रवणेन्द्रियं ग्राम्यगीतं न शृणुयात् यतिर्वनचरः क्वचित्। वनचरः नाम हरिणः मृगादयः ग्राम्यगीतं नाम एतद् वाद्यवादनादिकं वेणुवादनं वीणावादनम् इत्यादिकं श्रुत्वा यथा व्याधस्य जाले पतन्ति तथा सन्यासिनः यतयः अपि लौकिकानां गृहस्थानां परिधौ अधिकं न आगच्छेयुः। अतः पूर्वं यत्याश्रमाः वनेषु एव आसन्। हरिणद्वारा वयम् अस्माकं श्रवणेन्द्रियम् अन्यविषये न दातव्यम् इति हरिणद्वारा पठितवान्। मत्स्यः नाम मीनः जिह्वा चापल्याय तत्र बडिशं मध्ये एकः कीटः भवति। बडिशं तत्र मत्स्यग्राहकः बडिशं स्थापयति जले। तत्र बडिशस्य अग्रे एकः कीटः भवति। मत्स्यः कीटः मम आहारः इति आहाररूपेण कीटं ग्रहीतुं मुखम् उद्घाटयति। तदा तस्य मुखे बडिशस्य शृङ्खला बन्धितः भवति। तदा जिह्वा चापल्येन सः बन्धितः अभवत्। अतः जिह्वा चापल्यः न कार्यः इति मीनेन पठितवान्। जिह्वाग्रे मरणं ध्रुवम्, जिह्वाग्रे मित्रबान्धवाः, जिह्वाग्रे सर्वरोगाः। अस्माकं जिह्वा यदि वयं नियन्त्रणे स्थापयामः तदा अस्माकम् आरोग्यं बन्धुत्वं सर्वं रक्षितं भवति इत्यपि सुभाषितं वर्तते। इन्द्रियाणि जयन्त्याशु निराहारा मनीषिणः वर्जयित्वा तु रसनम् असौ रसे हि वर्ध्यते। अस्माकं जीवनरसं कुत्र अस्ति इत्युक्ते रसनायाम् अस्ति। अतः रसना निग्रहणीया इति मत्स्यद्वारा पठितवान्। पिङ्गला नाम एका वेश्यास्त्री। सा वेश्यकर्मणा जीवनं निर्वहति स्म। एकदा सा प्रतीक्षां कुर्वन्ती अस्ति। स्वीयगृहस्य द्वारि एकः विटः आगच्छति मम कृते यथेष्टं धनं लभ्यते इति प्रतीक्षायाम् अस्ति। परन्तु एकसप्ताहम् अभवत्, परन्तु कोऽपि न आगतवान्। नाम सामान्य वेशभूषणः आगतः चेत् एतैः अधिकं धनं न स्वीकर्तुं शक्यते इति तान् तिरस्कृतवती। धनिकाः आगच्छेयुः इति प्रतीक्षां कृतवती, परन्तु कोऽपि नागतवान्। सा खेदेन अन्तः गत्वा, रात्रिः अभवत्, अन्तः गत्वा निद्रां करोति। तदा निद्रायां चिन्तयति,
मम अभीष्टम् इच्छां पूरयितुं कोऽपि न आगतवान् इति अहं खेदं कुर्वन्ती अस्मि। परन्तु मम हृदये एव साक्षात् भगवान् अस्ति। तं भगवन्तं विस्मृत्य अहम् अन्यस्य स्मरणं कुर्वन्ती अस्मि। धिक् मम जन्म इति वेश्या भगवती मनः प्रसारितवती। अस्माकमपि तथैव सर्व ऐहिकभोगाः यथेष्टं भवन्ति, परन्तु तैः तृप्तिः अभवत् इति वयं सर्वदा न वदामः। किञ्चित् लब्धं चेत् इतोपि किञ्चित् आवश्यकम्, इतोपि किञ्चित् लब्धं चेत् इतोपि किञ्चित् अधिकम् आवश्यकम् आसीत् इति वयं वदामः। परन्तु अस्माकं मनस्तृप्तिनिमित्तम् अन्यान्य वस्तु अन्विष्य गच्छामः। यथा पिङ्गला विटान् अन्विषति स्म, परन्तु अस्माकं मनसि एव, अस्माकं अन्तरात्मनि एव परमात्मा अस्ति। सः यथेष्टं तृप्तिं ददाति यदि अस्माभिः स्मर्यते। अतः अस्माकं मनसि स्थितस्य भगवतः स्मरणमेव कार्यम् इति सा ज्ञानोदयं प्राप्तवती। अतः अस्माकं वस्तु, अस्माकं तृप्तिदायकं वस्तु अस्माकं समीपे एव अस्ति इति विषयं पिङ्गलाद्वारा पठितवान् इति अवधूतः वदति। कुररपक्षी, कुररपक्षी कृते एकः मांसखण्डः लभ्यते। तत् स्वीकृत्य खादनीयं, परन्तु अत्र अन्ये पक्षिणः सन्ति इति सः कुररपक्षी अन्यत्र गन्तुं प्रयतते। उड्डयनं कुर्वन् अस्ति। मध्ये तस्य मुखे आहारं दृष्ट्वा शेनः तस्य उपरि आक्रमणं कृत्वा तत् मांसखण्डं स्वीकृत्य गच्छति। तदा कुररपक्षी भयात् मुक्तः भवति। अस्माकं समीपे यत् किमपि वस्तु इत्यादिकम् अस्ति चेत्, अस्माकं समीपे यत् किमपि अमूल्यं वस्तु अस्ति चेत् अन्यः स्वीकरोति इति अस्माकं भयं भवति। यदि अस्माकं समीपे अमूल्यं वस्तु अस्ति चेत् तस्य उपरि अधिकं चिन्तनम् अकृत्वा तत् दानं वा कुर्मः अथवा तत् यथा समयम् उपयोगं कुर्मः चेत् अस्माकं भयं न भवति। अतः भयत्यागः अहं कुररपक्षीद्वारा पठितवान्। शिशुः मुग्धं मनः 3 वर्षपर्यन्तम् एषः मदीयः एषः त्वदीयः इति तस्य भावना नास्ति। यः आह्वयति तस्य समीपं शिशुः मुग्धहास्येन गच्छति। यं पश्यति यां पश्यति मुग्धरूपेण हासं करोति। तादृशं मुग्धस्वभावम् अहं शिशुद्वारा पठितवान्। कुमारी, एका कुमारी नाम 12 वर्ष ऊना या अस्ति सा कुमारी इति कथ्यते। 12 उपरि कन्या इति भवति। कुमारी, पूर्वकाले कुमारीणां विवाहक्रमः आसीत्। एका कुमारी द्रष्टुं वरः वरगृहिणः तस्याः गृहम् आगच्छन्ति। तदा एषा पुरातनकालीनं कथा। एषा गृहे व्रीहिं कूटयित्वा तण्डुलं रचयित्वा अन्नं करणीयम् आसीत्। तादृशसन्दर्भे एतस्याः हस्ते स्थित कङ्कणानि
शब्दं कुर्वन्ति। नाम अधिकशब्दः क्रियते चेत् एषः दरिद्रः इति। नाम अधिकं भाषणं करोति चेत् अथवा अधिकं वदति चेत् तस्य समीपे किमपि नास्ति इति लोकरूढिः। एषा बहिः वरगृहीयाः वरगृहस्थाः सन्ति। अहम् एतत् कुट्टनसन्दर्भे वलयशब्दः भवति इति वलयं सर्वं निष्कास्य तण्डुलं रचनां करोति। विना शब्दं तण्डुलं निर्मितवती एकः अस्ति च एकमेव वलयः अस्ति, एक एव वलयः अस्ति। नाम एकः अस्ति चेत् कोलाहलः कलहः न भवति। एकः स्तः अस्ति चेत् ताडनशब्दः नास्ति, द्वौ स्तः चेत् ताडनशब्दः भवति। एवं न भवेत्, एकः एव भवितव्यम् इति कुमारी द्वारा अहं पठितवान्। बाणनिर्माता शस्त्रास्त्रनिर्माता इति चिन्तयामः। एकः शस्त्रास्त्रनिर्माता बाणं तीक्ष्णं कुर्वन् अस्ति, तावत् तस्य मनः तत्र तीक्ष्णतायाम् अस्ति, परन्तु तस्य समीपे एव चक्रवर्ती गतवान्, परन्तु एषः न ज्ञातवान्। नाम अस्माकं वयं यत्किमपि कार्यं स्वीकुर्मः चेत् तत्र कार्ये तन्मयता आवश्यकी इति पाठं, तन्मयता तल्लीनताम् अहं तत्र शस्त्रास्त्र निर्मापकेन ज्ञातवान्। सर्पः गृहं न निर्माति। वयं वदामः सर्पवल्मीक इति। वल्मीकं निर्माति एकजाति पिपीलिका अथवा मूषकाः निर्मान्ति। तत्र सर्पः गत्वा एषः मम प्रदेशः इति फुत्कारेण तत्र स्वयाजमान्यं प्रदर्शयति। तथा एव अस्माकं जीवनं कलियुगधर्मः 100 वर्षाणि, 100 वर्षनिमित्तं यत्र कुत्रापि यदा कथञ्चित् जीवनं कर्तुं शक्यते। तन्मध्ये एतत् मम गृहं, मदीयं गृहं निर्मातव्यम् इति यदि गृहम् इत्यादिकं निर्माणं कुर्मः तत् अस्माकं देहावसान अनन्तरम् अन्यस्य निमित्तं गच्छति। अतः गृहनिर्माणमपि न कार्यम् इति। नाम यतयः गृहनिर्माणं मठनिर्माणं न कुर्युः, निरन्तरं सञ्चारे एव भवेयुः इति पाठम् अहं सर्पद्वारा पठितवान्। ऊर्णनाभः स्वनाभीतः एव ऊर्णस्य निर्माणं करोति। अनन्तरं तदेव जालरूपेण रचयति। वयं पश्यामः ऊर्णस्य जालं, ऊर्णनाभस्य जालं सर्वत्र पश्यामः। तत्र लघु लघु कीटाः बन्धिताः भवन्ति। तानेव कीटान् ऊर्णनाभः स्व आहाररूपेण स्वीकरोति। तथा एव भगवान् एतत् जगत् सर्वं निर्माति। अनन्तरं जगत् सर्वं स्वस्मिन् एव लयं करोति। अतः अन्यस्य दोषः वा गुणः वा अस्माकं पुरतः आगच्छति चेत् वयं जानीमः चेत् तत् स्वीकृत्य अस्माकम् उदरे रक्षणीयम्। यदि प्रकाशकार्यः यः दोषं कृतवान् तस्य पुरतः एव एक एव आहूय सूचयित्वा एवं न एवं करणीयमासीत् इति
मार्गदर्शनं कर्तुं शक्यते। तस्य दोषाधिकं तस्मिन् क्षणे एव सार्वजनिकरीत्या कृत्वा तस्य अपमानं न कार्यम् इति विषयं पूर्णलाभेन पठितवान्। कोशकीटः अन्तिमः कोशकीटः। कोशकीटः किं करोति? एकं कीटं गृहीत्वा आनीय तस्य उपरि ताडयन् भवति। सः कीटः तदेव चिन्तयन् अन्यः कीटः अपि ताडनं स्वीकृत्य सः अपि कोशकीटः भवति। तथा एव वयं यदा भगवतः चिन्तनं निरन्तरं कुर्मः चेत् वयमपि भगवत् लोकं प्राप्नुमः। वयं सर्वदा संस्कृतदिनं केवलं श्रावणपूर्णिमा इति एकं दिनं न, अस्माकं प्रत्येकराज्येषु प्रत्येकभाषासु अपि सर्वासु अपि संस्कृतशब्दाः निरन्तरं यथेष्टं सन्ति। अतः वयं तत् काले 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 उपयोगं कुर्मः। अतः संस्कृतदिनम् एकं दिनं न, आवर्षमपि संस्कृतवर्षं, भरतवर्षं संस्कृतवर्षम् इति अस्मिन् सन्दर्भे उक्त्वा अहं विरमामि। धन्यवादः।